प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी आङ्ग्लेय हास्य अभिनेतुः चलच्चित्रनिर्देशकस्य श्री चार्ली चाप्लिन् महोदयस्य मरणदिनं क्रिस्मस् दिने सर्वकारः जनाश्च आचरितवन्तः। सप्तसप्तत्यधिक एकोनविंशतिशततमवर्षे डिसेम्बर् मासस्य पञ्चविंशतिदिने एव अस्य मृत्युः अजायत। विश्वचलच्चित्ररङ्गस्य श्रेष्ठप्रतिभाधनस्य अस्य बाल्यकालं शुभकरं न आसीत्। बाल्ये एव मातृपितृविवाहविच्छेदात् परं स्वस्य पञ्चमवयसि एव मातुः अनारोग्यहेतोः रङ्गे गातुं सः आरभत। बालकात् कलाकारात् स्वस्य 88 वयसि यावत् सः निशब्दचलच्चित्ररङ्गे सक्रियरूपेण वर्तमानः आसीत्। महोदयः अयं द्विवारं प्रत्येक ऑस्कर् पुरस्कारम् अलभत। सर्वोत्तम अभिनेता, सर्वोत्तम हास्यचलच्चित्रस्य निर्देशकः इति च अस्य पुरस्कारयोः निदानं। ततः परं 40 वर्षात् परं द्वितीयपुरस्कारं च सः अलभत। अस्य 30 प्रधानचलच्चित्रेषु द ग्रेट् डिक्टेटर्, सिटी लाइट्, मॉडर्न् टाइम्स्, ए किङ्ग् इन् न्यूयार्क्, बिहैण्ड् द स्क्रीन् प्रभृतीनि चलच्चित्राणि प्रधानतया परिकल्प्यन्ते। आदराञ्जलयः। केरळराज्ये तीव्रवर्षस्य साध्यता अस्तीति पर्यावरणज्ञानसङ्घः न्यवेदयत्। सविद्युतगर्जनसहितः वर्षः एव येषु दिनेषु प्रवक्ति स्म। 25 दिनात् आरभ्य 39 दिनं यावत् दक्षिणतमिळ्नाडुतीरं कन्याकुमारी देशे च 35 प्रभृति 55 किलोमीटर् जवयुक्तः मरुतः चक्रवातश्च आगन्तुमेव साध्यता। ते मृगमनुष्याणां वैद्युत आशयविनिमय शृङ्खलानां वैद्युतचालकबन्धितानां गृहोपकरणानां च कृते बृहत् विनाशं करिष्यन्तीति पर्यवेक्षकसङ्घः न्यवेदयत्। धन्यवादः।